ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। इदानीं वयम् अष्टादशाध्याय भगवद्गीतायाः अष्टादशाध्यायं पठामः। अष्टादशाध्याये षट्पञ्चाशत्तमश्लोकः अस्माभिः पठितः, एतावत्पर्यन्तं पठितम्। अत्र विषयः कः इत्युक्ते एकपञ्चाशत्तमश्लोकादारभ्य श्रीकृष्णः किम् उक्तवान् बुद्ध्या विशुद्धया युक्तः धृत्या आत्मानं नियम्य च इत्येवं श्लोकैः पञ्चश्लोकैः वा षट् श्लोकैः किमुक्तवान् ज्ञानिविषये उक्तवान्। निश्चयात्मिका बुद्धि ब्रह्मात्मत्व विषय बुद्ध्या विशुद्धया इत्युक्ते विशुद्धा बुद्धि शब्दस्य अर्थः कः? विशुद्धा बुद्धिः इत्युक्ते अहं ब्रह्मास्मि इति बुद्धिः। तत् कथा सा बुद्धिः कथं जायते इत्युक्ते श्रवणमनन अध्यास श्रवणमनन परिपाकवशात् इत्यपि श्रीकृष्णेन उक्तं। श्रीकृष्णेन न भाष्यकारैः उक्तं, व्याख्याकारैः अपि उक्तं। श्रवणमनन परिपाकवशात् संशय शून्या बुद्धिः इति। इत्येवं यः भवति सः किं करोति? सः विविक्तसेवी भवति। अर्थात् चित्तस्य किम् एकाग्रता प्राप्तये अन्य कमपि विविक्तदेशं प्राप्य तत्र आत्मानुसन्धानं करोति, लघ्वाशी भवति। अर्थात् हितभुक् भवति। एवमेव यदा वाक्कायमानसः भवति इत्येवं 250 दृष्टः। अनन्तरं कथं भवति? अनन्तरं शमदमादीनाम् अभ्यासं करोति। शमदमादीनाम् अभ्यासं कुत्र? 350 अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहम् इत्यादि सर्वाण्यपि विमुच्य इत्यादीनि सर्वाण्यपि विमुच्य निर्ममः शान्तः इत्युक्ते किं जीवनमात्रेऽपि ममत्वभावः निर्गतः इति। निमित्तं यानि कर्माणि करणीयानि भवन्ति तान्येव करोति, अन्यानि कर्माणि न करोति इति यत्र विषयः। सः ब्रह्म भूयाय कल्पते, सः ब्रह्म भवनाय अर्थात् ब्रह्म भवितुम् अर्हौ भवति। अनन्तरं च ब्रह्मभूतः पञ्च षट् षट् न 54 श्लोके ब्रह्मभूतः प्रसन्नात्मा इति। ब्रह्मभूतः इत्युक्ते अहं ब्रह्मास्मि इति यः ज्ञातवान् ब्रह्मवित् इति। ब्रह्मभूतः इत्युक्ते ब्रह्मवित्, ब्रह्मप्राप्तः इति। सः कथं भवति? न शोचति न काङ्क्षति, समः सर्वेषु भूतेषु भवति इत्येवं तत्र 54 उक्तम्। अनन्तरमपि 50 षट्पञ्चाशत्तमश्लोके अपि यः आत्मानुसन्धानं करोति तस्य स्थितिः कीदृशी भवति? अर्थात् ज्ञानिविषये अपि एतावत्पर्यन्तम् उक्तम्। सर्वकर्माण्यपि सदा कुर्वाणः मद्व्यपाश्रयः। यद्यपि ज्ञानी किमपि कर्म करोत्यपि किं न 55 तत्र कर्मयोगिनः प्रस्तावः। 55 ज्ञानिविषयः, 55 श्लोकपर्यन्तं ज्ञानविषयः। भक्त्या मामभिजानाति यावान् यश्चास्मि इति। अर्थात् यावान् इत्युक्ते सगुणब्रह्म स्वरूपं जानाति, यश्चास्मि इत्यत्र यः अहमस्मि इति। अर्थात् निर्गुणब्रह्मस्वरूपं सः जानाति इति। ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं। विशते इत्युक्ते ज्ञानमेकत्र प्रवेशः अन्यत्र इति तत्र भेदः नास्ति। भेदः इत्युक्ते कालभेदः नास्ति इति। ज्ञान काले एव सः ब्रह्मभूतो भवति, ब्रह्मभूतः भवति इति। ब्रह्मभूतः इत्युक्ते ब्रह्मवित् ब्रह्मैव भवति इति। ज्ञानविषये ज्ञानानन्तरं प्रवेशः इति भिन्नक्रमः नास्ति अत्र। ज्ञानप्राप्ति समकालमेव ब्रह्म भवति इति अत्र 55 उक्तः। 56 अर्जुनस्य विषयः। अर्जुनं साक्षात् अत्र श्रीकृष्णस्य उद्देशः कः?
श्रीकृष्णस्य उद्देशः वेदान्तशास्त्रस्य बोधनमिति वर्तते एव, वेदान्तशास्त्रस्य बोधनं वर्तते एव, परन्तु साक्षात् तस्य पुरतः कः वर्तते? साक्षात् अर्जुनः तस्य पुरतः वर्तते। अर्जुनेन किं करणीयम्? अर्जुनेन स्वधर्मः आचरणीयः। इदानीं स्वधर्माचरणे प्रवर्तनीयः सः अर्जुनः प्रवर्तनीयः। अत एव श्रीकृष्णः तम् उद्दिश्य इदानीं वक्ष्यति। षट्पञ्चाशत्तम श्लोके अपि एवमेव उक्तं, सर्वकर्माण्यपि सदा कुर्वाणः मद्व्यपाश्रयः मत्प्रसादादवाप्नोति इत्येवम् उक्तवान्। अत्र कर्मयोगस्य स्तुतिः इति शङ्कराचार्यैः स्वभाष्ये उक्तमासीत्। किं तत्र शङ्कराचार्याः किं लिखितवन्तः? स्वकर्मानुष्ठानेन अर्थात् स्वकर्माणि कुर्वन् कर्माणि सर्वाण्यपि भगवदर्पणं करोति इति। अनन्तरं किं भवति? सः ज्ञाननिष्ठा योग्यता लक्षणां सिद्धिं प्राप्नोति इति पूर्वश्लोकेषु उक्तं दृष्टम् अस्माभिः। ज्ञाननिष्ठा योग्यतां प्राप्नोति, सा अपि सिद्धिः एव। संसिद्धिं लभते नरः इति उक्तं खलु। कीदृशी संसिद्धिः इत्युक्ते ज्ञाननिष्ठा योग्यतालक्षणा संसिद्धिः इति। ज्ञाननिष्ठा ज्ञानयोग्यता इत्युक्ते ज्ञानमार्गे प्रवेष्टुं तस्य अर्हता सः अर्हः भवति। अर्थात् कर्मयोगानुष्ठानेन चित्तशुद्धिं प्राप्य अनन्तरं वैराग्याभ्यासः करणीयः। तूष्णीं कर्मयोगेन साक्षात् मोक्षसिद्धिः न भवति खलु। कर्मयोगं कृत्वा प्रथमसोपानः प्रथमसोपानरूपेण कर्मयोगः अनुष्ठातव्यः। कर्मयोगानन्तरं किं भवति? कर्मयोगानन्तरं चित्तशुद्धिं प्राप्नोति। अनन्तरं च वैराग्याभ्यासः करणीयः। शमदमादि प्राप्तव्यानि भवन्ति। यः कश्चित् कर्मयोगी भवति चेदपि तस्य रागद्वेषौ भवतः खलु। कर्मयोगी भवति चेदपि रागद्वेषौ भवतः। स्वकर्मानुष्ठाने किञ्चित् चित्तशुद्धिः प्राप्ता काचित्, परन्तु तत्र रागद्वेषौ इत्यादि चित्त मलानि सन्ति खलु। तेषां मलानाम् अपाकरणं करणीयं खलु। अत एव वैराग्याभ्यासः करणीयः। अत एव मत्प्रसादात् ईश्वरस्य प्रसादेन इत्युक्ते परम्परया कर्मयोगः परम्परया मोक्षसाधनं भवति इति पूर्वकक्षायां यः श्लोकः पठितः, अर्थात् षट्पञ्चाशत्तमश्लोके कर्मयोगिविषयः दृष्टः। इदानीमपि स एव तत्र अनुवर्तते, कर्मयोगिविषयः एव अनुवर्तते अग्रिमश्लोकेषु अपि। सप्तपञ्चाशत्तम अष्टपञ्चाशत्तम आगामि श्लोकेषु किं श्रीकृष्णस्य उद्देशः कः? तस्य पुरतः साक्षात् अर्जुनः वर्तते। सः स्वधर्मानुष्ठाने प्रेरयितव्यः, स एव उद्देशः खलु। अत एव श्रीकृष्णः कर्मयोगिविषये अग्रिमश्लोकेषु अपि प्रस्तावः वर्तते। सप्तपञ्चाशत्तमश्लोकादारभ्य अपि। इदानीं श्रीनिवासः कृपया पठतु श्लोकम्। तथैव आचार्य। चेतसा सर्वकर्माणि मयि संन्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव। चेतसा सर्वकर्माणि, एक एव शब्दः, सर्वाणि कर्माणि इत्येव। सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगम् इति द्वितीय एकवचनशब्दः। योगः इति शब्दः खलु, बुद्धियोगम् इति द्वितीय एकवचनं। बुद्धियोगम् उपाश्रित्य मच्चित्तः सततं भव, सुलभः शब्दः एव। तत्र चेतः इत्युक्ते कः? चेतः इत्युक्ते बुद्धिः खलु। कीदृशी बुद्धिः? पूर्वश्लोकेषु किमुक्तं तत् आनेतव्यं भवति। अत्र चेतसा इत्युक्ते विवेकबुद्ध्या इति वर्तते। कीदृशः विवेकः? आत्मानात्मविवेकः इत्यपि वक्तुं शक्नुमः, परन्तु आत्मानात्मविवेकपर्यन्तं सः न गतवान्। कर्मयोगी तावत्पर्यन्तं न गतवान्। इदानीं कुत्र अस्ति? स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः इति कक्ष्यायामेव वर्तते। स्वकर्मानुष्ठाने एव वर्तते, स्वकर्मानुष्ठानस्तरे एव वर्तते। स्वकर्मणा परमेश्वरप्रीतिः भवति इति या बुद्धिः भवति सा बुद्धिः इति अत्र। स्वकर्मानुष्ठाने एव ईश्वरस्य प्रसादः भवति इति वयमपि वदामः खलु।
करोमि यद्यत् सकलं परस्मै नारायणाय इति समर्पयामि इति वदामः अनुदिनम्। एवम् अत्रापि स्वकर्मानुष्ठानेन परमेश्वरप्रीतिः भवति इति बुद्ध्या इति अत्र स्वीकरणीयः। कस्मात् कारणात् इत्युक्ते अत्र प्रस्तावः कस्य इत्युक्ते कर्मयोगिनः प्रस्तावः। अस्माभिः सर्वत्र भगवद्गीतायां यथा वयं दृष्टवन्तः पूर्वमपि शङ्कराचार्याणाम् अवतारिकाः अवश्यं पठनीय द्रष्टव्याः। चेतसा सर्वकर्माणि इत्युक्ते सर्वाण्यपि नित्यनैमित्तिकानि इति। सर्वकर्माणि इत्युक्ते काम्ये निषिद्धकर्माणि सः न करोति खलु। यः कर्मयोगी भवति काम्यकर्माणि न करोति, निषिद्धकर्माणि कदापि न करोति, नित्यनैमित्तिकानि यानि करणीयानि भवन्ति। एवमेव वर्णाश्रमविहितानि अपि भवन्ति। वर्णाश्रमविहितानि इत्युक्ते उत्तम उदाहरणतया ब्राह्मणः इति वदतु। ब्राह्मणः इत्युक्ते अध्ययनम् अध्यापनं विद्या यजनं याजनं इत्यादीनि करणीयानि खलु। दानं परिग्रहः इति 6 कर्माणि अवश्य करणीयानि उक्तानि। अत्र सर्वकर्माणि इत्युक्ते नित्यनैमित्तिकानि। एवमेव क्षत्रियस्य विषये युद्धमपि यदि अवश्यं चेत् युद्धं करणीयमेव। धर्म रक्षणार्थं युद्धं करणीयमेव भवति। नानाहं युद्धं न करिष्यामि इति न वक्तव्यम्। एवं सर्वकर्माणि मयि सन्न्यस्य इत्युक्ते ईश्वरार्पणबुद्ध्या, सन्न्यस्य इत्युक्ते समर्प्य, मयि ईश्वरार्पणबुद्ध्या समर्प्य मत्परः इति शब्दस्य अर्थः कः? अहमेव परः यस्य सः स मत्परः खलु। अहमेव परः इत्युक्ते उत्कृष्टः। अत्र अहमेव परः अर्थात् अत्र कर्मयोगे एव सः तृप्तो न भवति। कर्मयोगस्य अनन्तरं किमपि अन्यद्वर्तते, भगवतः ज्ञानं प्राप्तव्यम् इति अग्रे किमपि कश्चित् मोक्षः इति वर्तते, पुरुषार्थः वर्तते इति ज्ञानम् अपि मनसि निधाय इति। मत्परः इत्युक्ते न केवलं सदा सर्वदा भगवद् भजनं करोति, तत्र भजनमण्डलीं स्थापयित्वा भजनं करोति इति न, आत्म विचारः अपि आत्मविचारमपि करोति इति। अत्र बुद्धियोगमुपाश्रित्य इति अनन्तरवाक्ये वर्तते। बुद्धियोगम् उपाश्रित्य, बुद्धियोगशब्दस्य अर्थः कः? शङ्कराचार्याणां भाष्ये समाहितबुद्धित्वम् इति लिखन्ति ते। समाहितबुद्धिः, समाहित इत्युक्ते सम्यक् एकत्र स्थापिता बुद्धिः इति। कीदृशः? कर्म एवं बन्धहेतुः भवति चेत् तदेव ईश्वरार्पणबुद्ध्या क्रियते चेत् चित्तशुद्धिः भवति। चित्तशुद्ध्यनन्तरं किं करणीयं? चित्तशुद्धिं प्राप्य तूष्णीं भवितव्यं वा? किमपि आत्मविचारः करणीयः। यदि अत्र शङ्करानन्दभाष्यं यदि वयं पश्यामः चेत्, व्याख्यां पश्यामः चेत् तत्र ते लिखन्ति गृहस्थेन अपि, वयं सर्वे अपि गृहस्थाः, गृहस्थैरपि किञ्चिदिव न वेदान्तवाक्यविचारः करणीयः इति ते लिखन्ति। गृहस्थैरपि, गृहस्थः अहं केवलं पञ्चमहायज्ञाः इत्यादिषु एव प्रवर्तयिष्यामि इति न, वेदान्तवाक्यविचारः अपि करणीयः गृहस्थैरपि इति। कर्मयोगिना अपि किं करणीयम् इत्युक्ते वेदान्तवाक्यविचारः करणीयः इति। तूष्णीं तत्रैव न स्थातव्यम्। अग्रे किमपि वर्तते, यदि BA यः पास् करोति तत्रैव तृप्तेन न भवितव्यम्, अग्रे गन्तव्यम् इति। परम्परया अस्माकं 4 पुरुषार्थाः सन्ति खलु। धर्मपुरुषार्थे एव न स्थातव्यम्, अपि तु अग्रे अपि गन्तव्यम् इति अत्र ज्ञातव्यम्। बुद्धियोगशब्दः अत्यन्तं मुख्यशब्दः अत्र। बुद्धियोगम् उपाश्रित्य इति अत्यन्तं कीलकमिति वदामः खलु, अत्यन्तं मुख्यः शब्दः। बुद्धियोगम् उपाश्रित्य मच्चित्तः इत्युक्ते मय्येव चित्तं यस्य सः मच्चित्तः इति। मय्येव चित्तं यस्य सः मच्चित्तः सततं भव। अत्र कस्मात् कारणात् वेदान्तवाक्यविचारः करणीयः इत्युक्ते अस्माकं धर्मः द्विविधो हि वेदोक्तो धर्मः इति श्रीकृष्ण शङ्कराचार्यैः प्रप्रथममेव उक्तं खलु। कुत्र? सम्बन्धभाष्ये, भगवद्गीतायाः भाष्यस्य आरम्भे एव तैः उक्तं द्विविधो हि वेदोक्तो धर्मः, प्रवृत्तिलक्षणः निवृत्तिलक्षणश्च इति तैरुक्तं खलु। प्रवृत्तिलक्षणः धर्मः कर्मयोगे भवति, परन्तु निवृत्तिलक्षणधर्मः कुत्र भवति? यदा सः वैराग्याभ्यासं करोति, एवमेव किञ्चित् वैराग्याभ्यासम् इत्युक्ते शमदमादि अभ्यासं करोति, एवमेव तूष्णीं शमदमादि वैराभ्यासमेव न, वेदान्तवाक्यानां विचारः अपि करोति।
एवं करोति चेत् एव सः अग्रे गन्तुं शक्नोति खलु। एवम् अत्र निवृत्तिमार्गे अपि तेन भवितव्यम् इति। निवृत्तिमार्गे अपि भवति चेत् तस्य कर्माणि अत्यन्तं परिशुद्धानि भवन्ति। अग्रे गत्वा वानप्रस्थाश्रमे वा अनन्तरं वा सः मोक्षं प्राप्तुं अर्हो भवति इति अत्र उद्देशः। अनन्तरश्लोकं पठतु श्रीनिवास। मच्चित्तः। श्रीनिवास कुत्रचित् गतः वा? अहमेव पठिष्यामि। मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत् त्वम् अहङ्कारात् न श्रोष्यसि विनङ्क्ष्यसि इति अत्र श्लोकः। मच्चित्तः सर्वदुर्गाणि। सर्वदुर्गाणि इत्युक्ते सर्वाणि दुर्गाणि। दुर्गाणि इत्युक्ते अत्र दुर्गं किमपि नास्ति। दुर्गम् इत्युक्ते फोर्ट्, किमपि फोर्ट् नास्ति। दुःखेन गन्तुं योग्यं, दुःखेन अतिगन्तुं योग्यम् इति दुर्गम् इति। दुःखेन अतिगन्तुं योग्यम् इत्युक्ते किमपि ग्रेट् ऑब्स्टेकल इति वदामः खलु। दुःखेन अतिगन्तुम् इत्युक्ते गन्तुं। गन्तुं शब्दस्य अति इति उपसर्ग एव। अतिगन्तुं योग्यानि कानि तानि इत्युक्ते सर्वदुर्गाणि। साधनमार्गे कानि अस्माकम् ऑब्स्टेकल्स् भवन्ति? साधनमार्गे अस्माकम् ऑब्स्टेकल्स् लौकिकानि ऑब्स्टेकल्स् न। प्रमोशन न प्राप्तवान्, न प्रमोशन प्राप्स्यसि इति अत्र विषयः न। लौकिकानि दुर्गाणि न, अत्र आध्यात्मिकानि दुर्गाणि एव अत्र स्वीकरणीयानि। आध्यात्मिकानि दुर्गाणि इत्युक्ते कामक्रोधादीनि इति अत्र मधुसूदन सरस्वत्याः व्याख्यायां ते लिखन्ति। अत्र सर्वदुर्गाणि मच्चित्तः अहमेव चित्तः यस्य सः, मयि एव चित्तं यस्य सः इति वदति खलु। सः सर्वदुर्गाणि दर्शयसि त्वं सर्वदुर्गाणि दर्शयसि इत्युक्ते तव कष्टानि सर्वाण्यपि निर्गतानि भवन्ति इति न। राज्यं प्राप्स्यसि, सुखेन त्वं सर्वाणि सुखानि प्राप्स्यसि इति न। परन्तु सर्वदुर्गाणि इत्युक्ते कामक्रोधादीनि साधनमार्गे यानि दुर्गाणि सन्ति तानि सर्वाण्यपि सुलभेन तरिष्यसि इत्युक्ते तत्र तानि अतिक्रमितुं समर्थो भविष्यसि इति। अतिक्रमितुम् इत्युक्ते टु क्रॉस् ओवर्, टु गेट् ओवर्। अतिक्रमितुम् अतिक्रमणम् इति वदामः खलु। तानि सर्वाण्यपि तरिष्यसि, अतिक्रमिष्यसि इति। मत्प्रसादात्, परमेश्वरप्रीतिवशात् इति। अत्रापि शङ्करानन्दव्याख्यायाम् एवमेव ते लिखन्ति। मदनुग्रह प्राप्त आत्मज्ञानविज्ञानात् इति। मदनुग्रहात् किं भवति? शनैः शनैः आत्मविज्ञानं भवति इति। यदा चित्तशुद्धिः भवति, ईश्वरप्रीतिः भवति। यदा ईश्वरप्रीतिः भवति सः गुरोः समीपं गच्छति, किञ्चिदिव श्रवणमननादिकं करोति, आत्मविचारं करोति। आत्मविचारस्य अनन्तरं श्रवणमननादिना आत्मज्ञानमपि प्राप्नोति। तत्सर्वमपि कथम् इत्युक्ते ईश्वरप्रसादादेव इति। ईश्वरप्रसादादेव इत्युक्ते अस्माकं यदा वयम् ईश्वरार्पणबुद्ध्या कर्माणि कुर्मः तदा ईश्वरस्य प्रसादः भवति। तेन अस्माकं ज्ञानप्राप्तिः इत्यपि शङ्करानन्दाः लिखन्ति। तदपि वयं स्वीकर्तुं शक्नुमः। मत्प्रसादात् सर्वदुर्गाणि तरिष्यसि इति। अत्र मच्चित्तः इत्युक्ते ईश्वरः एव अस्माकं सर्वकर्मणां साक्षी इति सर्वदा मनसि निक्षिप्य, यदि यानि यानि कर्माणि अहं करोमि तदा सर्वदा मया चिन्तनीयं, यानि यानि कर्माणि अहं करोमि तेषां कर्मणां साक्षी ईश्वरः एव, तेषां कर्मणां प्रेरकः अपि इत्येवम् ईश्वरेण विहितानि कर्माणि एव अहं करोमि इत्येवं बुद्ध्या मया करणीयानि इति। अनन्तरं च प्रथमवाक्ये अन्वयमुखेन उक्तवान्। मच्चित्तः भूत्वा त्वं सर्वदुर्गाणि करिष्यसि इति अन्वयमुखेन। इदानीं व्यतिरेकमुखेन वदति, किं यदि न करोषि चेत् विनङ्क्ष्यसि इति। अथ चेत् त्वम् अहङ्कारात् इत्युक्ते किम्? अहङ्कारात् इत्युक्ते अहमेव जानामि, स्वकर्म इत्युक्ते स्वकर्म युद्धं खलु। युद्धमिति हिंसायुक्तमस्ति। अहं तु मयि तु हिंसा प्रवृत्तिः नास्ति इति। युद्धमपि हिंसायुक्तमति, अत एव न करिष्यामि। अहमेव सर्वं जानामि, युक्तायुक्तं यत् करणीयं यत् न करणीयं, कर्तव्यं किं न कर्तव्यं किम् इति अहमेव जानामि इति त्वं चिन्तयसि चेत्, अहङ्कारः इत्युक्ते तत्र कीदृशः गर्वः? अहं मम धर्मं जानामि इत्येव।
अथ चेत् त्वम् अहङ्कारात् न श्रोष्यसि न श्रोष्यसि चेत् न श्रोष्यसि चेत् अर्थात् स्वधर्मं न अनुतिष्ठसि चेत् इति न श्रोष्यसि इत्युक्ते न स्वधर्मं न अनुतिष्ठसि चेत् किं भवति विनङ्क्ष्यसि इत्युक्ते स्वधर्मस्य अननुष्ठानेन स्वधर्मस्य अननुष्ठानेन पापं प्राप्स्यसि इति पापं प्राप्स्यसि यद्यपि त्वं भिक्षाटनादिकं कर्म करोषि तदानीमपि लोकस्य रक्षणं न करोषि तव धर्मः कः इत्युक्ते लोकरक्षणमेव धर्मरक्षणमेव तव धर्मः यदि न करोषि चेत् त्वमपि विनक्ष्यसि एव यत्र श्रीकृष्णेन एकं मुख्यं वाक्यं तत्र उक्तम् धर्मः यदा धर्मस्य ग्लानिः यदा भवति यदा तूष्णीं ध्यायन्ति तूष्णीं पश्यन्ति चेत् ते अपि नश्यन्ति इति यत्र धर्मो ह्यधर्मेण सत्यं यत्र अमृतेन च अन्यते प्रेक्षमाणानां हतास्तत्र सभासदः इति कौरवसभायां श्रीकृष्णेन उक्तं खलु यत्र धर्मो ह्यधर्मेण यत्र धर्मः अधर्मेण हन्यते तदानीं तूष्णीं पश्यन्ति ते अपि विनश्यन्ति ते अपि नाशं प्राप्नुवन्ति इति श्रीकृष्णेन उक्तं खलु नङ्क्ष्यन्ति इति श्रीकृष्णेन उक्तं खलु तदेव अत्र स्मरणीयम् अथ चेत् त्वम् अहङ्कारात् न श्रोष्यसि विनङ्क्ष्यसि इति अनन्तरश्लोकं पठतु श्रीनिवास वर्तते वा तथैव आचार्य ओके यदहङ्कारम यदहङ्कारमाश्रित्य यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां वियोक्ष्यसि। ओके यत् यत् यदि यदि यत् न यदि यदि अहङ्कारम् अहङ्कारम् इति अत्र द्वितीय एकवचनशब्दः अहङ्कारः इति पुंलिङ्गशब्दः खलु अहङ्कारम् आश्रित्य यदि त्वम् अहङ्कारम् आश्रित्य इति अहङ्कारम् आश्रित्य इत्युक्ते अहङ्कारम् अवलम्ब्य अहङ्कारः इति शब्दस्य पूर्वश्लोके यदुक्तं तद् स एव अर्थः पूर्वश्लोके किं तत्र अहङ्कारः इत्युक्ते अहमेव युक्तायुक्तं कर्तव्यम् अहमेव जानामि इति बुद्धिः अहङ्कारम् आश्रित्य न योत्स्ये योत्स्ये इति शब्दः खलु तत्र सन्धिवशात् योत्स्ये इति भवति न योत्स्ये इति मन्यसे मिथ्या एष मिथ्यैव इत्यपि पाठान्तरं वर्तते मिथ्या एष व्यवसायः ते व्यवसायः इत्युक्ते तव निश्चयः ते निश्चयः तव निश्चयः प्रकृतिः कस्मात् कारणात् मिथ्या इत्युक्ते कस्मात् कारणात् तव निश्चयः मिथ्या इत्युक्ते प्रकृतिः इत्युक्ते तव क्षत्रियस्वभावः एव वर्तते क्षत्रियस्वभावः एव त्वां प्रेरयिष्यति नियोक्ष्यति नियोक्ष्यति चेत् युजुर्योगे खलु युजुर्योगे तत्र किं प्रकृतिः एव तं तत्र नियोक्ष्यति इत्युक्ते प्रकृतिः एव त्वां प्रेरयिष्यति तत्र इति अत्र पश्यामः पूर्वश्लोके अपि अन्वयमुखेन उक्तवान् व्यतिरेकमुखेन अपि उक्तवान् श्रीकृष्णः अस्मिन् श्लोके अपि पुनः व्यतिरेकमुखेन एव वदति वार्निङ्ग् रूपेण अर्जुनाय अर्जुनः पुरतः वर्तते अर्जुनः यदि स्वधर्माचरणं न करोति चेत् किं स्वधर्माचरणं न करोति चेत् सः धर्मस्य रक्षणं न करोति इति धर्मरक्षणार्थमेव श्रीकृष्णः उत्पन्नः अत एव धर्मरक्षणं करणीयम् इत्युक्ते अर्जुनेन स्वधर्माचरणः करणीयः स एव विषयः अत्र यत् यत् इत्युक्ते यदि इत्युक्ते यदि चेत् इति यदि त्वम् अहङ्कारमाश्रित्य अहङ्कारम् अहमेव जानामि सर्वमपि अहमेव धार्मिकः अहं युद्धात्मकं कर्म न करिष्यामि इति यथा इदानीमपि अस्माकं लोके वयं पश्यामः आधुनिककाले अपि अस्माकं सेक्युलर् महाशयाः वदन्ति खलु न सर्वाणि मतानि समानानि एव सर्वाणि तत्र आहूतव्यानि यद्यपि शत्रवः अस्माकं देशम् आगच्छन्ति चेदपि अस्माभिः किमपि न वक्तव्यं शत्रवः आगच्छन्तु लोके ते अपि सिटिजन्स् भवन्तु इत्येवम् इदानीमपि अस्माकं सेक्युलर्स् वदन्ति खलु तेषां
धर्मरक्षणविषये वा देशरक्षणविषये वा तेषां बुद्धिः एव न भवति। केवलं तूष्णीम् अहङ्कारमेव भवति। अहङ्कार एव भवति। अहङ्कारः कीदृश अहङ्कारः? वयमेव सर्वोत्तमाः इति है मोरल् ग्रौण्ड् इति आङ्ग्लभाषायां वदन्ति। है मोरल् ग्रौण्ड् मध्ये ते वसन्ति। वयमेव सर्वं जानीमः, वयमेव धर्मिष्ठाः, वयमेव सर्वं जानीमः। शत्रवः इति अन्ये जनाः यद्यपि शत्रुभावं मनसि निधाय एव आगच्छन्ति चेदपि एते जनाः किं वदन्ति? न न न, एते जनाः सर्वे अपि अस्माकं आगच्छन्तु। ये जनाः अस्माकं देशे प्रवेष्टुम् इच्छन्ति, रोहिङ्ग्याः भवतु वा टेररिस्ट् वा भवतु, सर्वे जनाः आगच्छन्तु इति तेषां वृत्तिः। ते अस्माकं वोटर्स् भविष्यन्ति इति। ते एव अस्माकं वोटर्स् भविष्यन्ति, वयमेव तत्र राज्ये स्थास्यामः इत्येवं तेषां बुद्धिः भवति खलु। एतादृशाः सेक्युलर्स् अत्र अहमेव धर्मिष्ठः, अहमेव सर्वं जानामि, अहमेव कर्तव्यं वा अकर्तव्यं वा किम् इति अहं जानामि इति अहङ्कारम् आश्रित्य इत्युक्ते अवलम्ब्य, अहङ्कारबुद्धिम् अवलम्ब्य न योत्स्ये। अहं न योत्स्ये। अत्र पश्यन्तु, साक्षात् न योत्स्ये। त्वं यदि न योत्स्ये इति मन्यसे इति साक्षात् अर्जुनं प्रति वदति। एतावत्पर्यन्तं यदि यः कश्चित् एवं करोति चेत् एवं भविष्यति, यः कश्चित् एवं करोति चेत् इति तृतीयं तत्र किं प्रथम पुरुषे उक्तवान्। इदानीं तु मध्यमपुरुषे, साक्षात् मध्यमपुरुषं स्वीकृत्य वदति, न योत्स्ये इति त्वं मन्यसे इति। न योत्स्ये, अहं युद्धं न करिष्यामि इति अन्येषां विषये कर्माचरणम् इति इत्यादीनि विषयानि उक्तानि। परन्तु अत्र स्वविषये, साक्षात् अर्जुनस्य विषये एव, तव विषये अहं वदिष्यामि, न योत्स्ये इति अहं त्वं मन्यसे चेत्। इदानीमपि जनाः चिन्तयन्ति खलु, अस्माकं धर्मः इदानीं कः? अस्माकं धर्मः अपि सिटिजन्स् रूपेण, सिटिजन्स् इत्युक्ते विशः इति संस्कृतभाषायां वदामः। विशः इत्युक्ते सिटिजन्स्, विट् विशौ विशः इति। विट् विशौ विशः इत्युक्ते वयं सर्वे वैश्याः इति न। वैश्याः इत्युक्ते वयं सर्वे अपि वाणिज्यं कुर्मः इति वा, कृषिगौरक्ष्यवाणिज्यं कुर्मः इति न। विशः इत्युक्ते सिटिजन्स् इति सामान्यार्थः अपि वर्तते। अस्माभिः किं करणीयम्? अस्माकं धर्मः डेमोक्रेसी इति वर्तते खलु, तस्य रक्षणं करणीयम्। तस्य रक्षणं करणीयम् इत्युक्ते किं करणीयं? प्रभाते एव उत्थाय तत्र वोट् यत्र भवति, मतदानकेन्द्रं यद् भवति तत्र गत्वा मतदानं करणीयं खलु। कस्मै वोट् दातव्यम् इति ज्ञात्वा तत्र वोट् दातव्यं खलु। एवं सर्वैरपि इदानीन्तनकाले सर्वैरपि धर्मरक्षणं करणीयं। यदि न केवलं अत्र क्षत्रियः न कश्चित् वर्तते इदानीन्तनकाले। तस्मिन् समये अर्जुनः, भीमः इत्यादि क्षत्रियाः आसन्। इदानीन्तनकाले के क्षत्रियाः इत्युक्ते क्षत्रियः न कश्चित् वर्तते। केवलं पालिसी रूपेण तत्र उपरि स्थित्वा प्रैम् मिनिस्टर् वा होम् मिनिस्टर् वा ते पालिसी रूपेण कांश्चन किं निर्णयानि कानिचन निर्णयानि अथवा निश्चयान् स्वीकुर्वन्ति। परन्तु अत्र तत्र अनुष्ठानं कैः करणीयम्? अस्माभिरेव तेषां पालनं करणीयम्। अस्माभिः सर्वैरपि स्वधर्मः आचरणीयः इति। न योत्स्य, अहं न योत्स्य, युद्धं न करिष्यामि इति त्वं मन्यसे चेत् किं भविष्यति? मिथ्या एव तव व्यवसायः। मिथ्या शब्दस्य अर्थः कः? मिथ्या इत्युक्ते तत्र माया इति न स्वीकरणीयम्। मिथ्या अस्ति नास्ति विचिकित्सा हेतुः इति न स्वीकरणीयम्। अत्र मिथ्या इत्युक्ते निष्फलः इति। अर्थात् यद्यपि त्वम् इदानीं अहं न योत्स्ये इति वक्ष्यसि, तदानीमपि अग्रे किं भविष्यति? अग्रे दुर्योधनः वा कर्णः वा आगत्य त्वां किमपि निन्दां कुर्वन्ति। तदानीं किं भवति? तां निन्दां सोढुं त्वं न शक्नोषि। तां निन्दां सोढुं न शक्नोषि। तव मनसि असहिष्णुता वर्तते। असहिष्णुता इत्युक्ते इंटालरेन्स्। यदि कश्चित् आगत्य अस्माकं पुरतः कश्चित् आगत्य निन्दां करोति, तव स्वभावः कः? क्षत्रियस्वभावः, रजोगुणः वर्तते। रजोगुणवशात् किं करिष्यसि? झटिति तस्य उपरि गमिष्यसि।
यद्यपि त्वम् इदानीं मम पुरतः न योत्स्ये इति त्वं वदसि, तदानीमपि तव प्रकृतिः त्वां नियोक्ष्यति। इत्युक्ते प्रकृतिः इत्युक्ते कः, कीदृशी प्रकृतिः? रजोगुणः, क्षत्रियस्वभावः। त्वयि त्वयि सर्वत्र सर्वदा रजोगुणः एव वर्तते इति पूर्वमपि अनेकानि युद्धानि कृतवान् अर्जुनः। इदानीं स्वबन्धून् अग्रे दृष्ट्वा इदानीं एवं सेण्टिमेण्टल् अभवत्, तूष्णीं मिथ्याकृपा तस्य मनसि आगता। परन्तु श्रीकृष्णः वदति, पुनः दुर्योधनः वा कर्णः वा तव पुरतः आगत्य किमपि वदन्ति चेत् किं तव कश्चित् अधिक्षेपं करोति, निन्दां करोति चेत् तव मनसि किं भवति? असहिष्णुता उत्पद्यते। असहिष्णुतावशात् त्वम् अवश्यं युद्धं करिष्यसि इत्येव सः तस्य उद्देशः। प्रकृतिः कथं नियोक्ष्यति इत्युक्ते नियोक्ष्यति इत्युक्ते प्रेरयिष्यति इति। प्रकृतिः कथं प्रेरयिष्यति? निन्दां न सोढुं शक्नोषि खलु त्वम्, अत एव पुनः युद्धं करिष्यसि इत्येव। प्रकृतेः अनुसारेण एव अस्माभिः सर्वैरपि कर्म करणीयम् इति। प्रकृतेः गमनम् एकस्मिन् मार्गे वर्तते। प्रकृतेः गमनस्य विरुद्धं वयं गन्तुम् इच्छामः चेत् तत्र किं तत्सर्वमपि अनर्थाय भवति। वयमपि अस्माकमपि पुरुषार्थप्राप्तिः भवति इति अत्र विषयः। यद् अहङ्कारमाश्रित्य न योत्स्येसि मन्यते, अहं न योत्स्य इति मन्यते, एषः तव व्यवसायः मिथ्या। एष व्यवसायः, एष निश्चयः, तव निश्चयः मिथ्या एव, निष्फलः एव। कुतः इति चेत् तव प्रकृतिः एवं वर्तते। तव प्रकृतिः एव त्वां प्रेरयिष्यति, युद्धं कर्तुं प्रेरयिष्यति इति अत्र विषयः। अत्र त्रयः श्लोकाः अस्माभिः पठिताः, अलमिति मन्ये। अत्र कश्चित् प्रश्नः वर्तते वा? धन्यवादः आचार्य। प्रश्नः नास्ति आचार्य। तर्हि अत्र स्थापयामः। हरिः ओम् तत्सत्।